स्वाहा ओम समानाय स्वाहा ओम अनाय स्वाहा तांबूलम भुगी फलं महादिव्यं नागभवेदयुतं अयनतनसहितं तांबूलं प्रतिगृह्यतां तांबूलं समर्पयामि श्रीमहागणाधिपतये नमः। तांबूलान्ते प्रदक्षिणां दक्षिणां ओम नमस्कार रक्ष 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 त्रैलोक्य सफलस्तु सदा। फलं निवेदयामि फलार्जरहिं ल मध्ये सुरमा प्रद्युम्नको आह्वान गरौँ। ओम आवाहनं समर्पयामि प्रद्युम्नाय नमः। आसनं कौशखण्डं समर्पयामि प्रद्युम्नाय नमः। पादयो पाद्यं समर्पयामि हस्तयो अर्घ्यं समर्पयामि मुखे आत्मन्यं समर्पयामि सर्वाङ्गे स्नानं समर्पयामि फलपत्रानन्दस्नानं समर्पयामि पूर्वस्नानं समर्पयामि। ओम प्रद्युम्नाय नमः। भूर्भुवः स्वः भू प्रद्युम्न पुलितोषि क्षमस्व। ओम अनिरुद्धाय नमः। प्रार्थना मोबाइलले फोटो खिच्यो भनेको प्रार्थना मन्त्र छैन। ओम प्रद्युम्नाय नमः। ओम अनिरुद्धाय नमः। अगाडि यहाँ कलश राख्नु। ओम अनिरुद्धाय नमः। आवाहनं आवाहनं पाद्यं समर्पयामि हस्तयोर्घ्यं समर्पयामि मुखे समर्पयामि सर्वाङ्गे स्नानं समर्पयामि पयोपञ्चामृत स्नानं समर्पयामि दुर्गा स्नानं समर्पयामि चन्दनं समर्पयामि अक्षतां समर्पयामि पुष्पं समर्पयामि लालां समर्पयामि नैवेद्यं समर्पयामि द्रव्यदक्षिणां समर्पयामि। ओम अनिरुद्धाय नमः। ओम इदं विष्णुचक्रमे।